श्रीवीराञ्जनेय सुप्रभातम्। श्रीवायुनन्दना वीरा अञ्जना गर्भसम्भवा उत्तिष्ठ जगदोद्धारा कर्तव्यम् भक्तपालनम्। उत्तिष्ठोत्तिष्ठ वज्राङ्गा उत्तिष्ठ करुणामया उत्तिष्ठ सुजनोद्धारा त्रैलोक्यम् पावनम् कुरु। श्रीरामचन्द्रपदसेवक पावनात्मा सीता सती हृदय शोक विनाशकारी सद्ब्रह्मचारि निज भक्त महोपकारी वीराञ्जनेय वरदा तव सुप्रभातम्। तव सुप्रभातमतिशक्तिशोभिता भव दुःखनाश सुजनेष्टदायका लवणाब्धिलङ्घन दया गुणात्मका शरणागताळि प्रिया वानरोत्तमा। सुग्रीव सेवक महाद्भुत धैर्यशाली श्रीरामदूत शुभदात सदा विजेता श्रीजाम्बवन्तनुत दैत्य मदापहारी वीराञ्जनेय वरदा तव सुप्रभातम्। मैनाकपूजित तनो महनीय वेषा श्रीवायुपुत्र नव व्याकरणज्ञ देवा सङ्गीतसारमय सेवित तापहारी वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीपारिजात तरुमूल निवास प्रीता श्रीराम नाम शुभ ध्यान निमग्न चित्ता भूतादिदुष्टगणमर्दन सौख्यदाता वीराञ्जनेय वरदा तव सुप्रभातम्। लङ्कापुरी गमन लङ्किणि गर्वभङ्गा स्वामी अशोकवन नाशक दिव्य शक्ता श्रीजानकी विमल दर्शन हर्ष चित्ता वीराञ्जनेय वरदा तव सुप्रभातम्। रामाङ्गुलीयक प्रदात सुभक्त श्रेष्ठा स्थूलातिसूक्ष्ममय रूपधरा महात्मा लङ्काधिनाथ सुत गर्व विदार स्वामी वीराञ्जनेय वरदा तव सुप्रभातम्। ब्रह्मास्त्रछेदक महोग्र स्वरूपधारी लाङ्गूल दिव्यमय पीठ विराजमान लङ्कापुरी विभवनाशक वीरश्रेष्ठा वीराञ्जनेय वरदा तव सुप्रभातम्। चूडामणि सहित वार्धि विलङ्घ्यमाना श्रीरामचन्द्र हृदयान्तरतापनाशा भक्ताळि दुःखहरणाचिर भाग्यदाता वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीकाञ्चनाद्रिकमनीय शरीरधारी श्रीपाटलास्य वरवज्र समाङ्गयुक्ता आदित्य मुख्य ग्रह सेवित पाद पद्मा वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीवानरेन्द्र गुणसान्द्र सुशान्त रूपा तापत्रयान्तक सुरारि गणापहारी सद्भक्त चित्त जलजान्तर नित्यवासा वीराञ्जनेय वरदा तव सुप्रभातम्। अष्टाङ्ग योगमय वाञ्छित भाग्यदाता दुष्टोग्रभूत गणवारण क्षेमकारी श्रीमन्दवासर प्रिया पवमान जाता वीराञ्जनेय वरदा तव सुप्रभातम्। त्वद्दिव्यरूप शुभ दर्शन मात्रमेव नाशं करोति दुरितानि क्षणार्धकाले श्रीवायुदेवतनया करुणान्तरङ्गा वीराञ्जनेय वरदा तव सुप्रभातम्। त्वन्नाम ध्यानमय भक्तगणानि सर्वम् द्वारे वसन्ति पवमान सुता कपीन्द्रा उत्तिष्ठ देहि तव दर्शन दिव्य भाग्यम् वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीमारुतीति हनुमेति कपीश्वरेति श्रीरामचन्द्र चरणाम्बुज सेवकेति गायन्ति शुद्ध मनसा तव भक्तवृन्दम् वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीनारदादिसुरमौनि सुपूजिताङ्घ्रे। त्रैलोक्यपूजितमहोज्ज्वलशक्तियुक्ता सञ्जीवनी गिरिधृतामलदिव्यहस्ता वीराञ्जनेय वरदा तव सुप्रभातम्। लाङ्गूलसञ्चलनमात्र विमर्ददैत्या रूक्षे क्षणेन दहिताखिलदानवाणे पर्जन्यसाम्यघनगर्जित दिव्यनादा वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीरामचन्द्र भजनोत्सुकचित्तवृत्ते दौर्जन्यपूरितसुरारिमदापहन्त्रे कारुण्यपूर्णहृदया विमलप्रवृत्ते वीराञ्जनेय वरदा तव सुप्रभातम्। श्रीयाञ्जनेय प्रतिग्रामपुराग्रद्वारे राजत्स्वरूप भवभीतिविनाशकारी योगीश योगमय योगवरेण्यवन्द्या वीराञ्जनेय वरदा तव सुप्रभातम्। दक्षिणाभिलङ्घनाय लङ्केश गर्वनाशिने सीताशोकविनाशाय सुप्रभातमिदं तव। श्रीमारुतीश्वर शुभङ्कर सुप्रभातम्। ये मानवाः प्रतिदिनं पठितुं विशुद्धा तेषां लभन्ति सकलेप्सितभाग्यवृद्धिम् नश्यन्ति शोकमखिलम् हनुमत्प्रसादा। पवमानसुता महिमा भरिता सुजनैकहिता चिरध्यानरता शुभदायक दैत्यनिकाय हता जय मारुति पालय मामनिशम्। रघुराम पदाम्बुज सेव्यमन अघ संहरणापतितोद्धरणा गगनान्तरगामि गुणाभरणा जय मारुति पालय मामनिशम्। धनपापहरा जनतापहर रघुराम सहोदर रोगहरा नवनीत समञ्चित श्रीहृदया जय मारुति पालय मामनिशम्। वरकाञ्चन शैल महोग्रतनो शरणागत वत्सल वायुसुता सुरमौनिनुतावर भावयुता जय मारुति पालय मामनिशम्। बलभीम मदान्तक सौख्यप्रदा घन पार्थरथाग्रस्थिता महिता जयकारक मङ्गलदात नमो जय मारुति पालय मामनिशम्। वरमध्वयतीन्द्र स्वरूप नमो गुरुराज समर्चित पाद नमो वरपञ्चमुखोज्ज्वल रूप नमो जय मारुति पालय मामनिशम्। विना त्वं कपीन्द्रा न वीरो न वीर सदा त्वत्सुनामं स्मरामि स्मरामि। प्रभो आञ्जनेया प्रसीद प्रसीद महावज्रकाया प्रयच्छ प्रयच्छ। विना त्वं कपीन्द्रा न वीरो न वीर सदा त्वत्सुनामं स्मरामि स्मरामि। प्रभो आञ्जनेया प्रसीद प्रसीद महावज्रकाया प्रयच्छ प्रयच्छ। शुभप्रदं राक्षसगर्वनाशम् कृपाकरं भक्तजनाभिरक्षम् वीराग्रजं वाञ्छितभाग्यदातम् श्रीवायुपुत्रं मनसा स्मरामि। शुभप्रदं राक्षसगर्वनाशम् कृपाकरं भक्तजनाभिरक्षम् वीराग्रजं वाञ्छितभाग्यदातम् श्रीवायुपुत्रं मनसा स्मरामि। दुर्वारदैत्यमदमर्दन शौर्ययुक्तौ अभ्यावतीर्णघनशक्तिविराजमानौ घोरातिघोरमयभूतगणापहारौ श्रीयाञ्जनेय चरणौ शरणं प्रपद्ये। दुर्वारदैत्यमदमर्दन शौर्ययुक्तौ अध्यावतीर्णघनशक्तिविराजमानौ घोरातिघोरमयभूतगणापहारौ श्रीयाञ्जनेय चरणौ शरणं प्रपद्ये। श्रीरामचन्द्र भजनोत्सुकनाट्यपूतौ सद्भक्तसङ्घनिरुतार्चितदीप्यमानौ। सङ्कष्टनाशनकरौ शुभभाग्यदातौ। श्रीयाञ्जनेयचरणौ शरणं प्रपद्ये। श्रीरामचन्द्रभजनोत्सुकनाट्यपूतौ। सद्भक्तसङ्घनिरुतार्चितदीप्यमानौ। सङ्कष्टनाशनकरौ शुभभाग्यदातौ।